श्रेयते राजाय विवेकानंद सूरये सच्चित् सुख स्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे वर्त समुदाय विष्टम इदानीं सुवर्त प्रकरणस्य आत्म किमर्थम करणीयः अस्य प्रकरणस्य आरम्भे किमस्ति प्रयोजनम् यस्य प्रयोजनस्य सिद्ध्यर्थम् अतः प्रकरणम् आरम्भणीयम् इत्येत् उच्यते सुवर्त समुदाय सूत्रेण प्रातिपदिक सूत्रेण स्वादि प्रत्ययानां विधानं सुवन्त प्रकरणे कृतम् एवं खलु इदानीम् अर्थवत्त्वं सुवर्तसमुदायनिष्ठमेव वर्तते प्रकृतिमात्रे अर्थवत्त्वं नास्ति उच्यते अर्थवत्त्वपरिष्कारः वर्तते एतत्संज्ञापदभूतविभक्तितरसमभिज्ञानानपेक्षया लोके अर्थविषयकबोधजनकम् अस्मिन् परिष्कारेऽपि लोके अर्थविषयकबोधजनकत्वम् अयम् अंशः प्रविष्टः वर्तते किञ्च व्यवहारे अर्थबोधनेच्छया उच्चरितत्वरूपम् अर्थवत्त्वम् विवक्षितमस्ति तर्हि लोके इत्युक्ते सामान्यतया आत्मप्रयोगे अर्थबोधनाय अथवा अर्थबोधनेच्छया उच्चरितत्वरूपम् अर्थवत्त्वं सुबन्ते तिङन्ते वा भवितुमर्हति आपौ अथवा सुपः प्रकृतिभूते प्रातिपदिके भवितुं नार्हति कुतः चेत् भगवता भाष्यकृता निषिद्धं वर्तते न केवला प्रकृति प्रोक्तव्या न केवल प्रत्यय तर्हि प्रकृतिमात्रस्य प्रयोगः निषिद्धः प्रत्ययमात्रस्य अपि प्रयोगः निषिद्धः कुत्र लोके शास्त्रीयप्रक्रियायां न निषिद्धः किन्तु लोके प्रकृतिमात्रस्य प्रयोगः निषिद्धः प्रत्ययमात्रस्य प्रयोगः निषिद्धः तथा लोके आत्मबोधनेच्छया उच्चरितत्वरूपम् अर्थवत्त्वं प्रकृतौ प्रत्यये वा भवितुं नार्हति कुत्र अस्ति सुबन्तसमुदाये तिङन्तसमुदाये वा तर्हि अत्र सुपः प्रकृतिभागस्य प्रातिपदिकसंज्ञा दृशिता प्रातिपदिकसंज्ञा अर्थवतः शब्दस्वरूपस्यैव भवति अर्थवत्त्वं तु सुबन्तसमुदाये इष्टं वर्तते मुख्यम् अर्थवत्त्वम् सुबन्त समुदाय निष्ठम अर्थवत्त्वं प्रकृति मात्रे आरोप्य आरोपित अर्थवतः शब्द स्वरूपस्य अर्थवद धातुर प्रत्ययः प्रातिपदिकं इति सूत्रेण प्रातिपदिक संज्ञा विहिता तदनंतरम् स्वौजस् इति सूत्रे
ज्ञात्राधिपदिकात् इत्यस्य अधिकारः वर्तते खलु। तर्हि स्वौजस् इति सूत्रस्य अर्थः सिद्धान्तकौमुद्यां भट्टोजी दीक्षितेन निगदितः ज्ञन्तात् आवन्तात् प्रातिपदिकात् च परे स्वादयः प्रत्ययाः स्युः। एवं खलु? तर्हि इदानीं प्रातिपदिकात् स्वादयः प्रत्ययाः विहिताः, किन्तु इमे स्वादयः प्रत्ययाः कस्मिन् अर्थे भवन्ति इति तु नोक्तं वर्तते। तथा च यस्य प्रत्ययस्य अर्थः न निर्दिष्टो भवति सः प्रत्ययः स्वार्थे भवति। एका परिभाषा वर्तते, अनिर्दिष्टार्थाः प्रत्ययाः स्वार्थे भवन्ति, परिभाषेन्दुशेखरे इयं परिभाषा वर्तते। यथा उरः प्रभृतिभ्यः कप् अर्थात् समासान्त प्रत्ययः, अच् प्रत्ययो भवतु, शच् प्रत्ययो भवतु, कप् प्रत्ययो भवतु, कन् प्रत्ययो वा भवतु, यस्य प्रत्ययस्य अर्थः न निर्दिष्टः वर्तते। यथा कन् प्रत्ययस्य अर्थः न निर्दिष्टः अस्ति, तर्हि कन् प्रत्ययः कस्मिन् अर्थे भवति? स्वार्थे भवति। यः अर्थः बालः इत्यनेन बुध्यते सः एव अर्थः बालक इति शब्देनापि बुध्यते। तदवत् इदानीं स्वौजस् इति सूत्रस्य यः अर्थः अस्माभिः ज्ञातः, तस्मिन् अर्थे स्वादयः प्रत्ययाः कस्मिन् अर्थे भवन्ति इति निर्देशः न वर्तते। तर्हि अत्रापि स्वादिप्रत्ययानाम् अर्थस्य अनिर्देशात् कप्रत्ययवत् इमे स्वादयः प्रत्ययाः अपि स्वार्थे भवेयुः। तथा च स्वादिप्रत्ययानां स्वार्थिकत्वं स्यात्, स्वादिप्रत्ययानां स्वार्थिकत्वं नेष्टम्। अतः स्वार्थिकत्वापत्तिवारणाय स्वादिप्रत्ययानां अर्थविशेषनिर्धारणाय च इदं सुवर्थप्रकरणम् आरब्धं वर्तते। अत्र भवतां प्रश्नः स्यात् यत् आचार्याः आपत्तिर्नाम दोषः, आपत्तिः इत्युक्ते दोषः, इदानीं कप्रत्ययस्य स्वार्थिकत्वं दोषाय न कल्प्यते, स्वादिप्रत्ययस्य स्वार्थिकत्वं दोषाय कल्प्यते, स्वार्थिकत्वापत्तिः अस्ति खलु, अतः स्वार्थिकत्वापत्तिवारणाय स्वादिप्रत्ययानाम् अर्थविशेषान् निर्धारयितुम् अधः प्रकरणम् आरब्धं वर्तते। तर्हि कप्रत्ययस्थले कन्प्रत्ययस्थले वा यदि स्वार्थिकत्वं दोषावहं न वर्तते चेत् अत्र सुप्रत्ययस्थले कथं स्वार्थिकत्वं दोषावहं स्यात् इति भवतां प्रश्नः स्यात्। किञ्च यदि स्वार्थिकत्वं दोषः स्यात् तर्हि भगवता पाणिनिना स्वार्थिकप्रत्ययानां विधानमेव न कृतं स्यात्, किन्तु अनेके स्वार्थिकाः प्रत्ययाः अपि पाणिनिना विहिताः वर्तन्ते। अतः किं प्रतिभाति? प्रत्ययानां स्वार्थिकत्वं दोषावहं न वर्तते इति प्रतिभाति। तर्हि अत्रापि अस्य प्रकरणस्य यदि आरम्भः न स्यात् तर्हि स्वादिप्रत्ययानां स्वार्थिकत्वम् आपद्येत इति स्वार्थिकत्वापत्तिः आपादिता, तस्याः स्वार्थिकत्वापत्तेः वारणाय अस्य प्रकरणस्य आरम्भः इति उच्यते, किन्तु इदं तु न सङ्गतं प्रतिभाति। यदि अत्र स्वार्थिकत्वम् आपत्तिः वर्तते चेत् बालक इत्यत्र विहितस्य कनः अपि स्वार्थिकत्वम् आपत्ति स्यात्,
तस्याः आपत्तेः वारणाय अपि कनर्थ प्रकरणम् कवर्थ प्रकरणम् आरब्धं स्यात् खलु, किन्तु तत्र स्वार्थिकत्वं न दोषाय अत्र स्वार्थिकत्वं दोषाय भवति कुतः इति चेत् उच्यते स्वादि प्रत्ययानां स्वार्थिकत्वं दोषाय वर्तते, कनादि प्रत्ययानां स्वार्थिकत्वं दोषाय नास्ति। कथम्? तर्हि ग्रामं गच्छति इत्यस्मात् वाक्यात् जायमाने शाब्दबोधे, इदानीं ग्रामं गच्छति इत्यस्मात् वाक्यात् कीदृशः शाब्दबोधः भवति? ग्रामकर्मक उत्तरदेश संयोगानुकूलः वर्तमानकालिकः व्यापारः, अयमेव शाब्दबोधः भवति खलु। तर्हि ग्रामं गच्छति इत्यस्मात् वाक्या कीदृशः शाब्दबोधः? व्यापारः, अयं शाब्दबोधः भवति। अस्मिन् शाब्दबोधे कर्मत्वं प्रकारतया भासते न वा? ग्रामकर्मक इति उच्यते खलु, तर्हि कर्मत्वं प्रकारतया भासते। इदानीं कर्मत्वं यदि प्रकारतया भासते तर्हि कर्मत्वप्रकारकशाब्दबोधं प्रति यत् किञ्चित् पदजन्यपदार्थोपस्थितेः कारणत्वं वक्तव्यम्। यतोहि वृत्त्या अनुपस्थिताः पदार्थाः शाब्दबोधे न भासन्ते। यत्किञ्चिन्निष्ठ पदनिष्ठ यत्किञ्चित् पदनिष्ठ वृत्त्या उपस्थिताः पदार्था एव शाब्दबोधे प्रकारतया विशेष्यतया वा भासन्ते इति नियमः। अन्यथा घटम् आनय इत्यादि एकसम्बन्धिज्ञानम् अपरसम्बन्धिन स्मारकं भवति इति नियमेन घटशब्दः गुणः वर्तते। कस्य? आकाशस्य। तर्हि इदानीम् एकसम्बन्धी भवति घटशब्दः, तस्य अपरसम्बन्धी वर्तते आकाशम्। तर्हि एकसम्बन्धिज्ञानं घटशब्दस्य श्रावणप्रत्यक्षं जातम् चेत् इदानीं घटपदज्ञानं जातं न वा? तर्हि एकसम्बन्धिज्ञानम् इत्युक्ते शब्दसम्बन्धिज्ञानं जातम्, अपरसम्बन्धिनः आकाशस्य स्मरणं जातम्। घटमानय इत्यस्मात् वाक्यात् जायमाने शाब्दबोधे यथा घटशब्दः अथवा घटपदार्थः भासते, घटशब्दः अपि भासते वैयाकरणानां नये, षोडाः प्रातिपदिकार्थाः इति भवन्तः जानन्ति खलु। न स्वस्ति प्रत्ययो लोके यः शब्दानुगमादृते अनुविद्धमिव ज्ञानं सर्वं शब्देन भासते। शब्दानुविद्धमेव ज्ञानं सर्वदा लोके भवति। शास्त्रे निर्विकल्पकं ज्ञानं स्यात् किन्तु लोके तु किमपि निर्विकल्पकं ज्ञानं न भवति, अत एव कारिकायां लोके इति प्रयुक्तम्। तर्हि विष्णुम् उच्चारय इत्यादौ विष्णुपदार्थः कः? आनुपूर्वी एव। तर्हि शब्दः अपि शाब्दबोधे भासते इति वैयाकरणानां सिद्धान्तः। येषान्नये शब्दः शाब्दबोधे न भासते तेषान्नये घटपदार्थस्तु शाब्दबोधे भासते खलु। तर्हि यथा घटमानय इत्यस्मात् वाक्यात् घटपदार्थ अर्थविषयकः शाब्दबोधः जायते, तदवत् आकाशपदार्थविषयकः शाब्दबोधः अपि स्यात्, किन्तु न भवति। कुतो न भवति? यतोहि तद्विषयकशाब्दबोधं प्रति तत्पदनिष्ठवृत्तिज्ञानजन्यपदार्थोपस्थितेः कारणत्वं वर्तते। इदानीं घटमानय इत्यस्मात् वाक्यात् घटपदार्थः
शाब्द बोधे भासते यतो ही घट पदार्थ बोध जनिका या सामग्री वर्तते तस्याम सामग्र्याम घटपदनिष्ठ वृत्ति ज्ञान जन्योपस्थिति अपि प्रविष्टा अस्ति साच उपस्थिति अत्र वर्तते इति कृत्वा घट पदार्थः घटमानय इत्येतद् वाक्य जन्य शब्द बोधे भासते किंतु आकाशार्थस्य बोधकः अत्र कश्चन शब्दः नास्ति अयम् भावः आकाश विषय विषयणी या उपस्थिति सा उपस्थिति यत्किंचित् पदनिष्ठ वृत्त्या न जाता वर्तते घटमानयेत्यत्र घटपदस्य आकाशे शक्तिः नास्ति आनय पदस्य वा आकाशे शक्ति नास्ति अतः आकाश रूपस्य अर्थस्य वाक्ये यत् प्रयुक्त यत्किंचित् पदनिष्ठ वृत्त्या अनुपस्थितत्वात् आकाश विषयकः शाब्दबोधः न भवति एवं खलु तर्हि एतेन अनुभवेन कश्चन कार्यकारणभावः निश्चितः स च कार्यकारणभावः तद्विषयकशाब्दबोधं प्रति तत्पदनिष्ठ वृत्तिज्ञानजन्य पदार्थोपस्थितिः कारणम् घटमानय इत्येतत् वाक्यजन्य शाब्द विषयत्वं कर्मत्वस्य सर्वानुभव सिद्धं वर्तते सर्वेषां नये कर्मत्वं शाब्दबोधे भासते एव किन्तु यदि सुवर्थनिर्णयः न क्रियते तथा सति घटमानय इत्यत्र घटपदस्य घटत्वावच्छिन्ने घटे शक्ति आन उपसर्गपूर्वक नीधातु हो आनयनानुकूल व्यापारे शक्ति ही आख्यातस्य वैयाकरण नये कर्तरी शक्ति ही तरी इदानीम कर्मत्वस्य उपस्थापकम् अत्र किमपि पदम् न वर्तते तरी इदानीम कर्मत्वम् की दृग्जातम् यत्किंचित् पदनिष्ठ वृत्त्या अनुपस्थितम् कर्मत्वम् जातम् तथा अस्याम स्थितौ घटमानय इत्येतत् वाक्यजन्य शाब्दबोधे भासमानं सर्वानुभव सिद्धं कर्मत्वं यद्वर्तते तस्य कर्मत्वस्य यत्किञ्चित् पदनिष्ठ वृत्त्या अनुपस्थितत्वात् घटमानय इत्येतत् वाक्यजन्य शाब्द अविषयत्वं प्रसज्येत तद्वारणाय सुवर्थ निर्णयः करणीयः यदा सुवर्थ निर्णयः क्रियते तदा अम्विभक्तेः कर्मत्वे शक्तिः तर्हि इदानीं कर्मत्व विषयक शाब्दबोधः जननीयः वर्तते तर्हि कर्मत्व विषयक शाब्दबोधं प्रति अम्पदनिष्ठ वृत्तिज्ञानाधीन कर्मत्वोपस्थितिः वर्तते इति कृत्वा कारणमपि अस्ति तस्मात् कर्मत्वविषयकशाब्दबोधरूपं कार्यं जायते अतः सर्वानुभवसिद्धकार्यकारणभावनिर्वाहाय सुवर्थनिर्णयः करणीयः कणादिस्थले तु तादृशः बोधः न सर्वानुभव सिद्धः वर्तते यस्य बोधस्य उपपत्त्यर्थं कश्चन कार्यकारण भावः कल्पनीयस्य सच कार्यकारण भावः कण प्रत्ययस्य अर्थ निर्णयं अंतरेण यदि न सिद्धस्य तदा कणर्थ निर्णयः अपि आवश्यकः किंतु तथा नास्ति बाल शब्द इदानीं बाल शब्देन कीदृशः अर्थबोधः जायते बालत्व प्रकारक बाल विशेष्यक शाब्दबोधः जायते तर्हि बालत्व सैव बोधः बालक शब्देनापि जायते तर्हि
बालत्व प्रकारक बाल विशेष्यक शाब्दबोधं प्रति बालपदनिष्ठ शक्ति ज्ञान ज्ञानाधीन पदार्थोपस्थिति कारणम् अयञ्च कार्य कारण भावः कण प्रत्ययस्य अर्थ निरूपणं विनापि कणार्थ निरूपणं अंतरेणापि अयं कार्य कारण भावः सिद्धः वर्तते इति कणार्थ निर्णयः न आवश्यकः। किंतु कर्मत्व प्रकारक शाब्दबोधं प्रति अंपदनिष्ठ वृत्तिज्ञानाधीन पदार्थोपस्थिति कारणं अयं कार्य कारण भावः यावत् पर्यन्तं अम् अर्थात् द्वितीया विभक्तेः कर्मणि अर्थे कर्मत्वे वा शक्तिः वर्तते इति न निश्चीयते तावत् पर्यन्तं कर्मत्व प्रकारक शाब्दबोधः एवञ्च कर्मत्व प्रकारक शाब्दबोधं प्रति यत् कारणं वर्तते तस्य कारणस्य सिद्धिः भवितुं नार्हति इति कृत्वा सुवर्थ प्रकरणं आरब्धं वर्तते। अवगतम्? तर्हि इदं प्रकरणं किमर्थम् आरब्धं? कर्मत्व प्रकारक शाब्द सर्वानुभव सिद्धः कर्मत्व प्रकारक यः शाब्दबोधः तस्य शाब्दबोधस्य उपपत्त्यर्थम् एवमेव अग्रेपि रामेण वाणेन हतो वाली इत्यादौ कर्णत्व प्रकारक शाब्दबोधः विप्रायगां ददाति इत्यत्र संप्रदानत्व प्रकारक शाब्दबोधः धावतः अश्वात् पतति इत्यत्र अपादानत्व प्रकारक शाब्दबोधः एवमेव कटे आस्ते इत्यादौ अधिकरणत्व प्रकारक शाब्दबोधः यः सर्वानुभव सिद्धः वर्तते तस्य उपपत्त्यर्थं सुवर्थ प्रकरणस्य आरम्भः करणीयः। इदमागतं? मध्ये यदि भवतां जिज्ञासा स्यात् तर्हि सम्यक् एवं तूष्णीं भूय न स्थातव्यं। भवन्तः यदि मध्ये प्रश्नान् कुर्वन्ति मां पृच्छन्ति चेत् इतोपि सम्यक्तया भवताम् अवबोधः स्यात्। अतः सानन्दम् अस्माभिः सुवर्थप्रकरणस्य विचारः करणीयः, अत्र चिन्ता न करणीया। पङ्क्त्यर्थस्य अवगमस्तु सरलया भाषया सरलया रीत्या यथा स्यात् तदर्थम् अहं नूनं यतिष्ये, नूनं भवतां बोधः भविष्यत्येव, तत्र चिन्ता न करणीया। किन्तु मध्ये यदि मनसि प्रश्नाः आयान्ति चेत् तस्य प्रश्नस्य समाधानमपि स्यात् तर्हि वरम्। हा हाँ, न क्लेशः न वर्तते, नास्ति। सुबन्ध समुदाय नाम सूप न प्रकृति तयोः समुदाय निष्ठ सुबन्ध समुदायः इत्युक्ते इदानीं सुबन्ध इत्युक्ते सुपनिष्ठ चर्माव्यवता निरूपकः समुदायः, सः सुबन्ध समुदायः। यत्र अलुक् भवति समासस्थलं वर्तते, यथा षष्ठ्या आक्रोशे दास्याः पुत्रः भवति खलु, तर्हि दास्याः पुत्रः इदम् एकं समस्तं पदं वर्तते। किन्तु अत्र द्वे सुबन्तपदे स्तः, एवं खलु? आक्रोशे इति किं? ब्राह्मणी पुत्रः। एवमेव वैयाकरणाख्या विकल्पः वर्तते, न न न वैयाकरणाख्यायां चतुर्थ्याः आत्मनेपदम् इदम् एकं पदम् अस्ति, पदद्वयं वा वर्तते? पदद्वयम् अस्ति, पदद्वयं। किन्तु चतुर्थ्याः अलुक् परस्य च, परस्मै पदं परस्मै भाषा, एकं पदम् अस्ति किन्तु द्वे सुबन्तपदे तत्र स्तः, अतः सुबन्तसमुदाये निष्ठम् इति उक्तं। तस्य सुबन्तनिष्ठम् इत्यपि वक्तुं शक्यते अथवा सुबन्ततदादिनिष्ठम्। सुबन्ततदादि इत्युक्ते सुप्रत्ययः अन्ते तस्य प्रकृतिः आदौ यस्य समुदायस्य भवति स समुदायः सुबन्ततदादि समुदायः कथ्यते। तर्हि वस्तुतः लोके अर्थवत्त्वं तु
सुबंत तदादौ एव अस्ति अस्ति खलु अस्ति अतः यत्र समासः जातः अस्ति परस्मैपदं तत्रापि सुबंत तदादित्वं वर्तते यतो हि परस्मैपदं इत्यत्र यः सुप्रत्ययः आगतः तस्य सुप्रत्ययस्य प्रकृतिः परस्मैपद इत्येव वर्तते तस्मात् सुबंत समुदाय निष्ठम् इत्यस्य अर्थः सुबंत तदादि निष्ठ एवं खलु सुबंत तदादौ असमास स्थले रामः इत्यत्रापि अस्ति एवञ्च परस्मैपदम् आत्मनेपदम् यत्र विभक्तेः अलुक् जातः वर्तते तत्रापि सुबंत तदादित्वं वर्तते अतः सुबंत मुख्यम् अनारोपितम् अर्थवत्त्वं सुबंत तदादिनिष्ठमेव वर्तते अवगतम् ज्ञातम् इदानीं प्रातः काले तर्हि सुबंत प्रकरणम् आरब्धम् आरब्धव्यम् इति आगतं खलु इदानीं सुबंत समुदाय निष्ठम् अर्थवत्त्वं प्रकृति मात्रे आरोप्य एतत् सर्वम् उक्तं खलु अयं सर्वोपि कल्पः कस्मिन् पक्षे वर्तते यस्मिन् पक्षे पञ्चकं प्रातिपदिकार्थः इति नाश्रियते तस्मिन् पक्षे अन्यथा यथा प्रथमायाः द्योतकत्वं वर्तते तदवत् द्वितीयायाः अपि द्योतकत्वमेव अस्ति तर्हि सुवर्थप्रकरणम् इत्युक्ते वाचकत्वपक्षे द्वितीयायाः वाच्यम् वाच्यार्थः कर्म वर्तते अस्मिन् पक्षे अथ च यदा कर्मणि द्वितीया इत्यस्य सुऔजस् इति सूत्रे एकवाक्यता न वर्तते तदा इदानीं पश्यन्तु क्रमं पश्यन्तु कथमस्ति आदौ सुबन्तप्रकरणस्य निर्देशः सिद्धान्तकौमुद्यां तदनन्तरं कारकप्रकरणस्य यदा सुबन्तप्रकरणम् अधीयते तदा तु जिज्ञासा न भवति यत् अं प्रत्ययः कस्मात् भवति यतो हि प्रातिपदिकाधिकारः वर्तते अतः जिज्ञासा न भवति कारकप्रकरणस्य अध्ययनसमये तु जिज्ञासा भवति यतो हि कर्मणि अर्थे द्वितीया संज्ञकः अम् औट् सस् प्रत्ययः भवति इदानीं जिज्ञासा स्या कस्मात् भवति यतो हि कर्मणि द्वितीया इत्यत्र प्रातिपदिकाधिकारः न वर्तते अतः जिज्ञासा वर्तते यदा आकांक्षा भवति तदा एव एकवाक्यता एकवाक्यता इत्युक्ते कश्चन सम्बन्धविशेषः सम्बन्धः कदा भवति आकांक्षायां सत्यामेव सुबन्तप्रकरणस्य अध्ययनकाले तु तादृशी आकांक्षा न भवति स्म अतः कर्मणि द्वितीया इत्यनेन सह तदानीम् एकवाक्यता न जाता यदा कारकप्रकरणं पठ्यते स्म तदा तु आकांक्षा जाता यतो हि अत्र प्रातिपदिकाधिकारः नास्ति चेत् इदानीं द्वितीयासंज्ञकः प्रत्ययः कस्मात् स्यात् इति आकांक्षा वर्तते अतः आकांक्षावशात् कर्मणि द्वितीया इत्युक्ते सर्वेषां विभक्तिविधायकानां सूत्राणां सुऔजस् इति सूत्रे एकवाक्यता भवति यदि तत्र एकवाक्यता जाता पुनः अस्य प्रकरणस्य आरम्भस्य प्रयोजनं नास्ति इति उच्यते तदा तत्रापि कारकप्रकरणं विभक्त्यर्थप्रकरणम् इति तु अस्ति एव खलु तत्रापि इदमेव प्रयोजनं वर्तते यत् प्रयोजनम् अत्र निरूपणीयं तत् प्रयोजनं कारकप्रकरणस्य अध्ययनकालेपि निरूपयितुं शक्यते यत् कारकप्रकरणं किमर्थम् आरब्धम् इदं प्रकरणं किमर्थम् आरम्भणीयं यतो हि रूपे तु शब्दानां या साधुत्वप्रक्रिया वर्तते तस्यां प्रक्रियायां भेदः न भवति इदानीं कर्मणि द्वितीयां कृत्वा हरिं भजति एवं खलु यदि हरिशब्दात् कर्मणि द्वितीया विभक्तिः क्रियते तदा रूपं किं भवति
हरिं भजति। राम शब्दात यदि द्वितीया विभक्ति क्रियते तदा हरिं रामं इत्यादि रूप। सुबंत प्रकरणस्य अध्ययन काले हरिं रामं इत्यस्य कथं सिद्धि प्रक्रिया अस्ति इति भवद्भिः अवगता न वा। अतः प्रक्रियायां तु विशेषः न भवति अपितु अर्थे विशेषः वर्तते एवं खलु। अतः तत्रापि सिद्धांतकौमुद्यां लघु सिद्धांतकौमुद्यां प्रौढमनोरमायां शेखर ग्रंथे वा कारक प्रकरणस्य आरंभे इदं प्रयोजनम् आपादयितुं शक्यते एवं खलु। यदा एकवाक्यता जाता तदानीं तु पंचकं प्रातिपदिकार्थः इति पक्षः वर्तते एव। अतः विभक्तेः तदानीं द्योतकत्वं वर्तते तस्मात् द्योतिका वाचिका वा स्युः द्युत्वादीनां विभक्तयः इति हरिकारिका अस्ति। अयं पक्षः वाचकत्वपक्षे योजयितुं शक्यः तस्मात् विभक्त्यर्थनिर्णयः इत्युक्ते यः वाच्यः अर्थः पुनश्च द्योतकत्वपक्षेपि प्रकरणारम्भस्य प्रयोजनम् अहम् अग्रे निरूपयिष्यामि। द्योतकत्वपक्षे अस्य प्रकरणस्य आरम्भः किमर्थं करणीयः तदा अग्रे निरूपयिष्यामि। शेखरग्रन्थे च द्योतकत्वपक्षेपि विभक्तीनां कश्चन अर्थः वर्तते इति भवद्भिः अवगतं स्यात्। यथा सर्वकर्म विहित द्वितीयादीनां कर्मत्वशक्तिमान् अर्थः अयं द्योत्यार्थः क्रियाकारक भावश्च तदर्थः एवं खलु। तर्हि क्रियाकारक भाव रूप संबंधस्य वाचिका द्वितीया वर्तते कष्टं श्रितः इत्यत्र कर्म क्रिया कारक कर्म कारक क्रिया भाव संबंधस्य वाचिका द्वितीया इति भाष्य प्रामाण्या। क्रियाकारक भाव संबंधस्य वाचिका द्वितीया कष्टं श्रितः इत्यत्र क्रियाकारक भाव संबंधस्य वाचिका द्वितीया इति भाष्यकारेण कंठरवेण उक्तं वर्तते। अतः यदा कर्म प्रातिपदिकस्यैव अर्थः वर्तते तदानीं द्वितीयायाः क्रिया कर्म भाव संबंधः अर्थः इति अर्थ ज्ञानाय इदानीं विभक्त्यर्थ निर्णयः आवश्यकः अवगतम्। तदनन्तरं तर्हि सुवर्थ प्रकरणम् आरब्धव्यं खलु। सुवर्थ प्रकरणमेव विभक्त्यर्थ प्रकरणम् इत्युच्यते। विभक्तयः इत्युक्ते सुविभक्तयः सप्त वर्तन्ते। पस्पसायां चत्वारि पदानि त्रयोस्य पादाः द्वे शीर्षे सप्त हस्ता स्वस्य त्रिधावद्धः पुरुषो वृषभो रोरवीति इति अस्ति खलु। तर्हि सप्त हस्तासो अस्य इत्युक्ते भाष्यकारैः व्याख्या कृता सप्त विभक्तयः एवं खलु। तर्हि विभक्तयः कति वर्तन्ते सप्त। तर्हि अस्मिन् प्रकरणे सप्त विभक्तीनां अर्थः निर्णेयः इति आयाति किन्तु भवतां ग्रन्थः वर्तते आश्रयः आश्रयोऽवधिरुद्देश्यं संबंधो शक्तिरेव वा यथायथं विभक्त्यर्था सुपां कर्मेति भाष्यतः एवं खलु। तर्हि अत्र कौण्डभट्टः व्याख्यानं कृतवान् अस्ति द्वितीया तृतीया सप्तमी विभक्तीनां आश्रयः अर्थः। तर्हि यदि सुवर्थनिर्णयः करणीयः वर्तते चेत् प्रथमोपस्थितत्वात् प्रथमायाः निर्णयं कृत्वा तदनन्तरं क्रमप्राप्तायाः द्वितीयायाः तृतीयायाः निर्णयः करणीयः आसीत् किन्तु
तथा निर्णयः न कृतः। प्रथमां विहाय द्वितीया तृतीया सप्तमी विभक्तीनां आश्रयः अर्थः इति व्याख्यानं कोण्डभट्टैः कृतं वर्तते। तर्हि प्रथमा विभक्तिः भट्टोजिदीक्षितेन कौण्डभट्टेन च कथं त्यक्ता इति भवतां प्रश्नः स्यात्। एवं खलु? तर्हि उच्यते यत् प्रथमा विभक्त्यर्थविषये कौण्डभट्टस्य भट्टोजिदीक्षितस्य नागेशभट्टस्य च द्योतकत्वपक्ष एव अभिप्रेतः वर्तते। अत्र वाचकत्वपक्षः द्योतकत्वपक्षः इति उभावपि पक्षौ द्वितीयावत् आचार्याणाम् अभिप्रेतौ न स्तः, अपि तु अत्र केवलं द्योतकत्वपक्ष एव अभिप्रेतः वर्तते, वाचकत्वपक्षः अभिप्रेतः नास्ति। कुतः? इदानीं रामः इत्यत्र प्रथमा विभक्तिः विधातव्या। तर्हि रामशब्दात् विहितायाः प्रथमायाः रामे रामत्वे पुंस्त्वे समवाये वा शक्तिः अङ्गीकर्तुं न शक्यते। कुतः? अनन्यलभ्यो हि शब्दार्थः इति कश्चन नियमः वर्तते। अस्य नियमस्य कः अर्थः? यः अर्थः अन्येन लभ्यो न भवति तस्मिन् एव अर्थे कस्यचित् प्रत्ययस्य कस्याश्चित् प्रकृतेर्वा शक्तिः कल्पनीया। तर्हि रामत्वे प्रथमायाः शक्तिः कल्पयितुं न शक्यते, रामव्यक्तौ वा प्रथमायाः शक्तिः कल्पयितुं न शक्यते। कुतः? यतोहि रामत्वम् अथवा रामव्यक्तिः यदि अनन्यलभ्यः स्यात् तदा एव तत्र प्रत्ययस्य शक्तिः कल्पयितुं शक्यते स्म, किन्तु तथा तु नास्ति। अतः राम इत्यस्मात् वाक्यात् जायमाने बोधे यः यः पदार्थः भासते सः सर्वोऽपि पदार्थः प्रकृत्या लभ्यः वर्तते, तस्मात् तत्र प्रथमायाः शक्तिः कल्पयितुं न शक्यते इति कृत्वा प्रथमायाः अनुवादकत्वमेव द्योतकत्वमेव। प्रकृत्या यः अर्थः उपस्थाप्यते सः एव अर्थः प्रत्ययेनापि अभिव्यज्यते द्योत्यते। एवं खलु? तस्मात् प्रथमायाः विचारः न कृतो वर्तते। प्रथमार्थविषये द्योतकत्वपक्ष एव अस्ति, वाचकत्वपक्षः नास्ति। द्वितीयायाः विषये तु द्योतकत्वपक्षः अपि अस्ति, वाचकत्वपक्षः अपि वर्तते। तस्मात् द्वितीया विभक्तिम् आरभ्य अत्र विचारः प्रवर्तते। अस्मिन् प्रकरणे प्रथमा कारिका अस्ति, आश्रयोरवधिरुद्देश्यः सम्बन्धः शक्तिरेव वा, यथायथं विभक्त्यर्थाः सुपां कर्मेति भाष्यतः। आश्रयः, अवधिः, उद्देश्यं, सम्बन्धः, सम्बन्धः यथायथं विभक्त्यर्थः, शक्तिरेव वा विभक्त्यर्थः। अत्र वा शब्दः विकल्पार्थकः न वर्तते। एवं कारिकायाः व्याख्या न करणीया यत् आश्रयः, अवधिः, उद्देश्यं, सम्बन्धः विभक्त्यर्थः अथवा शक्तिः विभक्त्यर्थः इति एवं व्याख्यानं न करणीयमस्ति।
बहुषु टीका ग्रंथेषु वा शब्दस्य विकल्पार्थकत्वं अंगीकृतं वर्तते, किंतु वा शब्दः अत्रत्यः वा शब्दः विकल्पार्थकः न वर्तते। तस्य कः अर्थः इति अहं वदामि, किंतु विकल्पार्थकः नास्ति। कुतः विकल्पः कदा संभवति? विकल्पः कदा संभवति? यदा द्वौ पदार्थौ स्याताम तदा एव विकल्पः। एवं खलु? यथा अत्र दुग्धं वर्तते, जलम अस्ति, तर्हि दुग्धं पीयताम जलं वा पीयताम इति वक्तुं शक्यते, यतो हि अत्र दुग्ध पदार्थः अपि अस्ति, जल पदार्थः अपि वर्तते इति कृत्वा द्वौ पदार्थौ अस्ततः, अतः अत्र विकल्पः कर्तुं शक्यते। चेत् दुग्धं पीयतां जलं वा पीयतां, अत्रत्यः वा शब्दः विकल्पार्थकः। यत्र विकल्पस्य प्रयोगः भवति तीयस्य ङित्सु वा उपसंख्यानम् अस्ति खलु, तीय शब्दान्तस्य विकल्पेन सर्वनाम संज्ञा भवति। तर्हि तस्य कः आशयः? एकदा सर्वनाम संज्ञा भवति, एकदा सर्वनाम संज्ञा न भवति, तत्रापि द्वौ पदार्थौ अस्तः, सर्वनाम संज्ञा पदार्थः तदभाव पदार्थश्च, अतः तत्र विकल्पः भवति। अत्र पश्यन्तु, कारिकायां एव शब्दः अपि वर्तते, संबंधः शक्ति एव वा, अत्र एव शब्दः अन्य योग व्यवच्छेदार्थकः वर्तते इति अग्रे ग्रंथकृता स्वयमेव मूले एव प्रतिपादयिष्यते। अतः विकल्पः कदा स्यात्? यदा शक्तिमत् कारकं शक्तिः कारकं इति द्वौ पक्षौ स्याताम तदा विकल्पः स्यात्, यत् द्वितीया विभक्तेः कर्मत्वशक्तिमान अर्थः अथवा कर्मत्वम अर्थः। किंतु सप्तमी पंचम्यौ कारक मध्ये इति सूत्रस्थ भाष्य प्रामाण्यात् शक्तिः कारकम् अयमेव पक्षः सिद्धान्तितः वर्तते इति अग्रे मूलग्रन्थे एव भूषणसार ग्रंथे एव अस्य व्याख्यानम् आगमिष्यति। केवलं इदानीं शक्तिः कारकम् अयमेव पक्षः सिद्धान्तितः वर्तते, तत्र च प्रमाणं वर्तते सप्तमी पंचम्यौ कारक मध्ये इति सूत्रस्थं भाष्यम्। तर्हि सप्तमी पंचम्यौ कारक मध्ये इति सूत्रस्थ भाष्य प्रामाण्यात् शक्तिः कारकम् शक्तिरेव कारकम् इति सिद्धान्तः कृतः। तर्हि व्यवच्छेदः कस्य जातः? शक्तिमत् कारकम् इति पक्षस्य व्यवच्छेदः जातः। तर्हि एव कारेण कस्य व्यवच्छेदः कृतः? इत्यस्य व्यवच्छेदः कृतः। तर्हि इदानीं कः पक्षः अवशिष्टः? तर्हि एक एव पक्षः अवशिष्टश्चेत् एकः पदार्थः भवति, तदा विकल्पः न संभवति। अतः वा इत्यस्य अर्थः वस्तुतः सिद्धान्ते शक्तिः एव यथा यथं विभक्त्यर्थः। वा इत्यस्य अर्थः वस्तुतः सिद्धान्ते, वस्तुतः सिद्धान्ते इति किमर्थम्? सप्तमी पंचम्यौ कारक मध्ये इति सूत्रस्थ भाष्य सिद्धान्ततः शक्तिः रेव यथा यथं विभक्त्यर्थः। अत एव भट्टोजी दीक्षितेन नागेश भट्टेन कर्मत्व शक्तिमान कर्मत्व शक्ति शक्तिमत् कारकम् इत्यस्य इत्यस्मिन् पक्षे द्वितीया विभक्तेः कर्मत्व शक्तिमान अर्थः क्रिया कारक वा तदर्थः इति उक्तम्।
अन्येषां अत्रैव ग्रंथकृद्भिः अत्रैव अग्रे पंचम्यर्थ निरूपणानन्तरं यदा शक्तिः कारकं अस्य पक्षस्य अवतरणं वक्ष्यन्ति तदा ते निरूपयिष्यन्ति यद् द्वितीया विभक्तेः कर्मत्वं शक्तिरेव अर्थः इति किमर्थं निरूपयिष्यन्ति इति अहं यथाक्रमं वदिष्यामि किन्तु वाय् शब्दः विकल्पार्थकः न वर्तते अपितु वा शब्दस्य अर्थः वस्तुतः सिद्धान्ते युक्तिः भवद्भिः अवगता इदानीं वा शब्दस्य अर्थः विकल्पः नास्ति अपितु वा इत्यस्य अर्थः वस्तुतः सिद्धान्ते शक्तिः एव यथायथं विभक्त्यर्थः इति व्याख्यानं तु कुत्रचित् टीकायां नोपलभ्यते इति भवतां प्रश्नस्य तर्हि वस्तुतः अत्र नास्ति अस्याः कारिकायाः व्याख्याने वा शब्दस्य अर्थः विकल्प एव कृतः वर्तते सः पाठः त्रुटितः वा शब्दस्य अर्थः तात्पर्यविषयीभूतः अर्थः वा इत्युक्ते सिद्धान्तः इति कुत्र व्याख्यानं कृतं वर्तते यदा अन्ते इत्युक्ते पञ्चम्यर्थनिरूपणानन्तरं शक्तिरेव कारकम् आश्रयः अवधि उद्देश्यं सम्बन्धः यथायथं विभक्त्यर्थः इति निरूपणानन्तरं शक्ति एव विभक्त्यर्थः इत्यस्य पक्षस्य यदा निरूपणं भवति तदा सर्वैः टीकाकृद्भिः शक्तिरेव विभक्त्यर्थः इति व्याख्या कृता वर्तते तर्हि तत्र एव शब्देन कस्य व्यावृत्तिः शक्तिमत् कारकम् इत्यस्य व्यावृत्तिः तर्हि तेषां नयेऽपि येषां नये अत्र अस्याः कारिकायाः व्याख्याने वा शब्दस्य अर्थः विकल्पः वर्तते तेषां नयेऽपि शक्तिरेव यथायथं विभक्त्यर्थः इति वदतां तेषां नयेऽपि एव शब्देन कस्य व्यवच्छेदः तर्हि एक एव पक्षः अवशिष्टः तर्हि तदानीम् एतेषां पूर्वोत्तरग्रन्थविरोधः वर्तते एतेषां टीकाकृतां पूर्वोत्तरग्रन्थविरोधः वर्तते यतोहि वा इत्यस्य अत्र अस्याः कारिकायाः व्याख्यानावसरे विकल्पः अर्थः यदा शक्तिरेव कारकं शक्तिरेव विभक्त्यर्थः इति पक्षस्य व्याख्यानावसरे एव कारेण शक्तिमत्कारकम् इत्यस्य व्यावृत्तिः अभिष्टा वर्तते तर्हि तदानीं तेषां नये एक एव पक्षः अवशिष्यते अतः कारिकास्थवाकारस्य विकल्पार्थकत्वं विरुध्येत तेषामपि अतः आदौ एव वा इत्यस्य अर्थः वस्तुतः सिद्धान्ते शक्तिरेव यथायथं विभक्त्यर्थः अवगतं तर्हि आश्रयः अवधिः उद्देश्यं सम्बन्धः यथायथं विभक्त्यर्थः शक्तिमत्कारकम् इति पक्षे वस्तुतः सप्तमी पञ्चम्यौ कारकमध्ये इति सूत्रस्थभाष्यप्रामाण्यात् शक्तिरेव यथायथं विभक्त्यर्थः तत्र किं प्रमाणं तर्हि उच्यते स्तुपां कर्मेति भाष्यतः भाष्ये द्योतिका वाचिका वास्युः द्वित्वादीनां विभक्तयः प्रसिद्धनियमस्तत्र नियमः प्रकृतेषु वा इयं कारिका अथ च सुपां कर्मादयोप्यर्था संख्या चैव तथा तिङां इयं कारिका च उपलभ्यते सुपां कर्मादयोप्यर्था संख्या चैव तथा तिङां तर्हि भगवता भाष्यकृता कण्ठरवेणैव सुपां कर्मादयः अर्थाः वर्तन्ते इति शक्तिमत्कारकम् इत्यस्य पक्षस्य निरूपणं कृतम्
तदनन्तरं सप्तमी पंचम्यौ कारक मध्ये इति सूत्रस्थ भाष्य व्याख्यानेन शक्तिः कारकम् इति पक्षस्यापि अवगमः अस्माभिः कर्तुं शक्यते। तस्मात् शक्तिमत् कारकम् शक्तिः कारकम् इति द्वावपि पक्षौ भाष्यकार सम्मतौ स्तः। अतः शक्तिः कारकम् शक्तिमत् कारकम् इति पक्षमादाय भट्टोजी दीक्षितेन आश्रयोरब्धिरुद्देश्यः संबंधः शक्तिरेव वा यथा यथं विभक्त्यर्था सुपान कर्मेति भाष्यतः इति कारिका निगदिता। इदानीम् अस्याः कारिकायाः व्याख्यानं तोंडभट्टेन क्रियते। द्वितीया तृतीया सप्तमी विभक्तीनां आश्रयः अर्थः। अत्र द्वितीया इत्युक्ते कारक द्वितीयायाः आश्रयः अर्थः। उपपद द्वितीयायाः न, उपपद द्वितीयायाः संबंधः अर्थः। द्वितीया तृतीया सप्तमी विभक्तीनां आश्रयः अर्थः अस्ति खलु। तत्र सर्वत्रापि कारक इति योजनीय द्वितीय कारक द्वितीयायाः आश्रयः अर्थः, कारक तृतीयायाः आश्रयः अर्थः, कारक सप्तम्याः आश्रयः अर्थः एवं खलु। तर्हि द्वितीया तृतीया सप्तमी विभक्तीनां आश्रयः अर्थः। अत्र प्रथमतया द्वितीया विभक्ति आगता एवं खलु। तर्हि द्वितीया विभक्तेः आश्रयः अर्थः वर्तते। इदानीं प्रश्नः स्यात् आचार्यः, द्वितीया विभक्तेः आश्रयः अर्थः कर्मणि द्वितीया इति सूत्रात् न लभ्यते खलु। इदानीं कर्मणि द्वितीया इति सूत्रं विभक्तीनां वाचकत्वपक्षे द्वितीया विभक्तेः शक्तिग्राहकतया उपयुज्यते कर्मणि द्वितीया इति सूत्र। तर्हि द्वितीया विभक्तेः कर्मणि अर्थे शक्तिः भगवता पाणिनिना बोधिता वर्तते। तथा सति एतेन किम् आगतं, यद् द्वितीया विभक्तेः कर्म अर्थः एवं खलु। अत्र कौण्डभट्टेन किम् उच्यते, द्वितीया विभक्तेः आश्रयः अर्थः। तर्हि सूत्रेण तु आश्रयार्थकत्वं द्वितीयायाः नायाति। सूत्रेण द्वितीयायाः किमर्थकत्वम् आयाति, कर्मार्थकत्वम् आयाति। साक्षात् भगवता पाणिनिना कर्मणि द्वितीया, कर्मणि इत्यत्र सप्तमी विभक्ति वर्तते, विषयत्वरूपवाचकत्वं सप्तम्यर्थः। अतः कर्मवाचिका द्वितीया। तर्हि द्वितीयाया यावत्पर्यन्तं कर्मणि शक्तिः न स्यात् तदा कर्मवाचिका द्वितीया भवितुमर्हति। तर्हि सूत्रकारेण द्वितीयायाः कुत्र शक्तिः बोध्यते, आन्लैन् माध्यमेन ये वर्तन्ते तेपि वदन्तु। भेदः, यदा शक्तिमत् कारकं तदा कर्म अर्थः, यदा शक्तिः कारकं तदा कर्मत्वम् अर्थः। तर्हि इदानीम् आश्रयः अस्ति खलु, अयं पक्षः शक्तिमत् कारकम् इति पक्षमादाय एवं खलु। अयं यदा शक्तिः कारकं तदा कर्मत्वं द्वितीयायाः अर्थः। नैयायिकैः अपि तथैव स्वीकृतं वर्तते, तस्य व्याख्यानम् अहम् अग्रे करिष्यामि। इदानीं कारकविषये द्वौ पक्षौ स्तः, शक्तिः कारकं शक्तिमत् कारकं। तर्हि आदौ अयं विचारः शक्तिमत् कारकम् इति पक्षमादाय एवं खलु। तर्हि शक्तिमत् कारकम् इत्यस्मिन् पक्षे द्वितीया विभक्तेः आश्रयः अर्थः वर्तते इति कौण्डभट्टस्य अभिप्रायः। किन्तु अत्र भवतां प्रश्नः स्यात् यत् सूत्रकारेण द्वितीयायाः कस्मिन् अर्थे शक्तिः बोधिता वर्तते, कर्मणि अर्थे
कुतः कर्मणि इत्यत्र सप्तमी विभक्ति वर्तते। एवं खलु सप्तमी विभक्ति कस्मिन् अर्थे भवति? अधिकरणे। अधिकरणं त्रिविधं औपश्लेषिकं वैषयिकं अभिव्यापकं च। तर्हि अत्र वैषयिका वैषयिकी सप्तमी वर्तते इत्युक्ते वैषयिकं अधिकरणं अस्ति। तर्हि अत्र विषयता च वाचकता रूपा विवक्षिता। तर्हि कर्मणि इत्यस्य अर्थः कर्मवाचिका द्वितीया। तर्हि यावत् पर्यन्तं द्वितीयायाः कर्म अर्थे शक्ति न स्यात् तावत् पर्यन्तं द्वितीया कर्मवाचिका भवितुम् अर्हति। तर्हि सूत्रकारेण द्वितीयायाः कस्मिन् अर्थे शक्तिः? कर्मणि अर्थे। कौण्डभट्टः किं वदति? आश्रये अर्थे। तर्हि सूत्रकारेण साकं विरोधः आयाति खलु? तदा स्वयमेव कौण्डभट्टः अग्रे व्याख्याति यत् कर्मणि द्वितीया इति सूत्रेण कर्मणि अर्थे द्वितीयायाः विधानं क्रियते। कर्म इत्युक्ते किं? क्रियाजन्य फलाश्रयः कर्म। क्रियाजन्य फलाश्रयः कर्म। तत्र ग्रामं गच्छति इत्यत्र द्वितीया विभक्तेः कः अर्थः? क्रियाजन्य फलाश्रयः। ये एवम् आक्षेपं कुर्वन्ति यत् द्वितीया विभक्तेः कर्म अर्थः सूत्रकार मतानुसारेण स्यात्, तेषां नये कर्म पदार्थः कः? क्रियाजन्य फलाश्रयः। एवं खलु अयमेव कर्म पदार्थः वर्तते क्रियाजन्य फलाश्रयः। तर्हि क्रियायाः फलस्य च गम धातुना उपस्थितिः वर्तते न वा? क्रिया गम धातुना लभ्या वर्तते न वा? एवञ्च क्रियाजन्यं फलम् उत्तरदेश संयोगरूपं फलमपि धातु लभ्यम् अस्ति न वा? तर्हि क्रिया धातुना लभ्या अस्ति, क्रियाजन्यं फलमपि धातुना लभ्यं वर्तते। तर्हि अनन्यलभ्यो हि शब्दार्थः इति न्यायेन केवलम् आश्रय एव अनन्यलभ्यः वर्तते। अतः द्वितीयायाः आश्रये एव शक्तिः सूत्रकारस्यापि अभिप्रेता वर्तते। इति धिया मया द्वितीयायाः विभक्तेः आश्रयः अर्थः उक्तः। एवं खलु तर्हि कर्मणि द्वितीया इति सूत्रेण कर्मण्यर्थे द्वितीयायाः विधानं क्रियते, कर्म च क्रियाजन्य फलाश्रयः। तत्र क्रियायाः फलस्य च धातु लभ्यत्वात् अनन्यलभ्यो हि शब्दार्थः इति न्यायेन आश्रयमात्रे एव द्वितीयायाः शक्तिः। अवगतम् ग्रन्थपङ्क्तेः आशयः? अवगतः। इदानीं प्रश्नस्य आचार्यः, इदानीं द्वितीयायाः आश्रये शक्तिः वर्तते इति कथं भवद्भिः समन्वयः कृतः? अनन्यलभ्यो हि शब्दार्थः, कर्म पदार्थः क्रियाजन्य फलाश्रयः, अत्र क्रिया फल आश्रय जन्यत्वं संसर्गमर्यादया भासते। तर्हि त्रयः पदार्थाः सन्ति, तेषु त्रिषु पदार्थेषु मध्ये क्रिया धातुलभ्या, फलमपि धातुलभ्यं, केवलम् आश्रयः ग्रामं गच्छति इत्यत्र विभक्तिम् अन्तरेण केनचित् अन्येन पदेन अयम् आश्रयः न लभ्यः वर्तते। तस्मात् अनन्यलभ्यः कः अस्ति? अतः आश्रये शक्तिः। किन्तु अत्रैव आक्षेपः, यदा गमधातुना क्रिया लब्धा, गमधातुना फलं लब्धं, तदवत् आख्यातेन आश्रयः अपि लब्धः वर्तते। ग्रामं गच्छति इत्यत्र हिङः कः अर्थः? प्रथमायां कारिकायामेव फलव्यापारयोर्धातुः आश्रये तु तिङः स्मृताः। तर्हि तिङः कुत्र
शक्ति वर्तते आश्रये, तर्हि आश्रयः अपि आख्यातेन तिङा लभ्य एव वर्तते, आश्रयः अपि अनन्यलभ्यः न जातः इति कृत्वा द्वितीयायाः आश्रयेपि कथं शक्तिः वक्तुं शक्यते इति प्रश्नः। अवगतम्? वदतु। न न न वदतु। किं किम्? न तद् बोधयामि। इदानीं प्रथमायां कारिकायां किम् उक्तम्? फलव्यापारयोर्धातुः आश्रयेतु तिङः स्मृतः। आश्रये इत्युक्ते फलाश्रये व्यापाराश्रये च इति व्याख्यानं। फलव्यापारयोः धातुलभ्यत्वात् अनन्यलभ्यो हि शब्दार्थ इति नियमेन आश्रये मात्रे तिङः शक्तिः उक्ता वर्तते। तर्हि अत्र तिङ् प्रत्ययस्य यदि आश्रये शक्तिः अस्ति तर्हि आख्यातेन तिङा आश्रयः लब्ध एव वर्तते, अनन्यलभ्यः नास्ति, तर्हि तत्रापि द्वितीयायाः कथं शक्तिः इति प्रश्नकर्तुः आशयः। सिद्धान्ती एवं समाधानं करोति यत् ग्रामं गच्छति इत्यत्र तिङा यः आश्रयः बोध्यते तस्मिन् आश्रये द्वितीयायाः शक्तिः न मया उच्यते। अत्र ग्रामं गच्छति इत्यत्र तिङ् प्रत्ययेन व्यापाराश्रयः बोध्यते, व्यापाराश्रये तु शक्तिः न मया द्वितीयायाः बोध्यते, अपि तु फलाश्रये शक्तिः बोध्यते। फलाश्रयस्तु केनचित् पदेन लभ्यमानः नास्ति, अतः फलाश्रयः अनन्यलभ्यः अस्त्येव। तदा प्रश्नकर्तुः पुनः प्रश्नः स्यात् यत् आश्रये शक्तिः बोध्यते खलु, तर्हि शक्तिः यदि आश्रये अस्ति चेत् इदानीं शक्यतावच्छेदकम् आश्रयत्वं खलु, शक्ततावच्छेदकं शक्ततावच्छेदकं तिङ्त्वं, तर्हि शक्ततावच्छेदकं यदि तिङ्त्वं तिङि वर्तते चेत् फलाश्रयनिरूपिता शक्तिः नास्ति इति कुतः वक्तुं शक्यते? यदि तिङः शक्तिः आश्रये अस्ति चेत् शक्यः कः? आश्रयः। अर्थः शक्यः भवति, पदं शक्तं भवति, तर्हि अर्थः वर्तते आश्रयः, सः शक्यः, पदमस्ति तिङ् तत् शक्तं, तर्हि शक्यता कुत्र अस्ति? शक्यतावच्छेदकं शक्यं किं वर्तते? शक्ततावच्छेदकं। तर्हि तिङ्त्वं गच्छति इत्यत्र तिङि अस्ति न वा? तर्हि फलाश्रयनिरूपिता शक्तिः नास्ति इति कुतः वक्तुं शक्यते? शक्यतावच्छेदकसत्त्वे शक्यसत्त्वस्य वचनसहस्रेणापि प्रतिपादयितुम् अशक्यत्वा। शक्यतावच्छेदकम् अस्ति, शक्तिः नास्ति इति वचनसहस्रेणापि प्रतिपादयितुं न शक्यते। कुतः? अहं वदामि, यदि अनेकवारं वदामि मम मुखे जिह्वा नास्ति, मम मुखे जिह्वा नास्ति, भवन्तः मन्स्यन्ते? तर्हि शक्ततावच्छेदकम् इत्यस्य अर्थः भवति शक्त्यवच्छेदकम्। कुतः? शक्तता इत्युक्ते शक्तिः, शक्तता इत्युक्ते शक्तशब्दात् तस्य भावस्त्वतलौ इति सूत्रेण तल् प्रत्ययः विहितः वर्तते भावे अर्थे। तर्हि एकः नियमः वर्तते, प्रकृत्यर्थप्रकारीभूतः अर्थः भावप्रत्ययेन उच्यते। भावप्रत्ययस्य या प्रकृतिः तत्र प्रकारीभूतः यः अर्थः सः अर्थः भावप्रत्ययेन उच्यते। तर्हि शक्तता इत्यत्र भावप्रत्ययः कः?
कल प्रत्यय भाव प्रत्ययस्य प्रकृति ही का वर्तते शक्ता तस्य अर्थः शक्त्याश्रयः शक्त इत्यस्य अर्थः तरी शक्त्याश्रय यथा घटाश्रयः घटपटः तरी अत्र प्रकारीभूतः अर्थः का भवति घटः तरी शक्त्याश्रयः शक्त इत्यस्य अर्थः तरी तल प्रत्ययस्य प्रकृतिः शक्त तदर्थः शक्त्याश्रयः तत्र प्रकारीभूतः अर्थः कः शक्तिः तरी शक्तता इत्यस्य अर्थः कः स्यात् यदि शक्ति एव नास्ति तरी कस्य अवच्छेदकं तिंत्वं स्यात् अतः शक्ति ही यदि न वर्तते चेत् शक्तता अवच्छेदकं तिंत्वं इति वक्तुं न शक्यते तस्मात् शक्तता अवच्छेदकं तिंत्वं अस्ति इत्युक्ते शक्ति ही वर्तते यदि फलाश्रय निरूपिता शक्ति ही तिंगि न वर्तते तदर्थं कश्चन यत्नः करणीयः सच यत्नः धात्वर्थ प्रकरणे भट्टोजि दीक्षितेन कृतो वर्तते कथम् अत्र ग्रामं गच्छति इत्यत्र विद्यमाने तिंगि फलाश्रय निरूपिता शक्ति ही न वर्तते कुतः फलव्यापारयोस्तत्र फले तङ्यक्षिणादयः शप स्नान आद्यास्तु द्योतयन्त्याश्रयान्वयम् सामान्यतया तिङ् प्रत्ययेन फलाश्रयस्य व्यापाराश्रयस्य वा बोधः न भवति अपितु सप स्नान इत्यादि विकरण प्रत्यय समभिव्याहृत तिङ् व्यापाराश्रयस्य बोधः सकर्मक धातु समभिव्याहृत भाव विहित यक प्रत्यय समभिव्याहृत तिङ् प्रत्ययेन फलाश्रयस्य बोधः इति धात्वर्थ प्रकरणे सिद्धान्तः कृतः सकर्मक धातु समभिव्याहृत सकर्मक भाव सकर्मक धातु समभिव्याहृत भाव विहित क्षीण यक समभिव्याहृत तिङा फलाश्रयस्य बोधः तर्हि सामान्यतया तिङः फलाश्रये शक्तिः न वर्तते अपितु समभिव्याहारतया तिङा यदि फलाश्रयस्य बोधः करणीयश्चेत् सकर्मक धातु समभिव्याहृत भाव कर्मणोः इति सूत्रेण विहित यक प्रत्यय चिण भाव कर्मणोः इति सूत्रेण विहित चिण प्रत्यय समभिव्याहृत तिङा एव फलाश्रयस्य बोधः अत्र द्वितीयायाः कस्मिन् अर्थे शक्तिः चिकीर्षिता फलाश्रये तर्हि अत्र तिङा फलाश्रयस्य बोधः भवितुं नार्हति यतो हि तिङा फलाश्रय बोधं प्रति सकर्मक धातु समभिव्याहृत भाव विधित चिण यक समभिव्यहारः कारणम् अत्र तु गच्छति इत्यत्र यक सकर्मक धातु समभि सकर्मक धातु विहित यक भाव विहित यक प्रत्ययस्य समभिव्यहारः न वर्तते सकर्मक धातु विहित सकर्मक धातु समभिव्याहृत चिण भाव कर्मणोः इति सूत्रेण विहित चिण प्रत्ययस्यापि समभिव्यहारः नास्ति तस्मात् फलाश्रयस्य बोधः तिङा भवितुं नार्हति अतः फलाश्रयः अनन्यलभ्य एव वर्तते तत्र फलाश्रयैकदेशं देशः फलं धातुना लभ्यं वर्तते तस्मात् पारिशेषात् आश्रये एव द्वितीयायाः शक्तिः स्वीकरणीया अवगतं खलु अतः अयं प्रश्नः स्यात् यत् आश्रया कथम् अनन्यलभ्यः वर्तते यतो हि प्रथमायां कारिकायां तु आश्रये तिङः शक्तिः उक्ता वर्तते
तरी तस्य समाधानं दातव्यं यत् सामान्यतया तिङा आश्रयस्य बोधः न भवति अपितु आश्रयस्य इत्युक्ते फलाश्रयस्य व्यापारस्य व्यापाराश्रयस्य व्यापाराश्रय बोधं प्रति तप श्रम इत्यादि विकरण प्रत्यय समभिव्यहार अपि कारणतया उपयुज्यते गच्छति इत्यत्र पश्यन्तु शप समभिव्याहृत तिङ् प्रत्ययः वर्तते अतएव व्यापाराश्रयस्य बोधः पच्यते इत्यत्र सकर्मक धातु विहित भावे अभाव कर्मणोः इति सूत्र विहित यत् प्रत्यय समभिव्याहारः वर्तते सकर्मक धातु समभिव्याहृत भाव विहित यत् प्रत्ययः वर्तते अतः तत्र फलाश्रयस्य तिङा बोधः भवति दल कृत्यन्तु तत्रैव धात्वर्थ प्रकरणे प्रतिपादितम् अस्ति अतः मया नोच्यते सकर्मक इति नोच्यते तदा पच्यते ओदनः स्वयमेव अत्र कर्मकर्तृप्रक्रियायां पच धातुः अकर्मकः वर्तते तत्र भावकर्मणोः इति सूत्रेणैव यक् प्रत्ययः केवलं भावकर्मणोः इति सूत्रेण विहित यक् प्रत्यय समभिव्याहृत तिङा फलाश्रयस्य बोधः तर्हि ओदनः स्वयमेव पच्यते इत्यत्रावि ते इत्यनेन फलाश्रयस्य बोधः स्यात् तद्वारणाय फलाश्रयस्य बोधः स्यात् स्यात् इत्युक्ते यदि उच्यते फलाश्रयस्य बोधः भवतु तदा कर्तृबोधकं पदं किम् अस्ति ओदनः स्वयमेव पच्यते इत्यत्र ओदनीति यदि फलाश्रयस्य बोधः स्यात् तर्हि ओदन शब्दात् तृतीयापत्तिः यतो हि कर्तृबोधकं कर्मणा कर्तृत्वविवक्षा कृता खलु अतः ओदन शब्दात् तृतीयापत्तिः तस्मात् अत्र फलाश्रयस्य बोधः न भवति अपि तु व्यापाराश्रयस्य ओदन एव ओदनस्यैव बोधः चिकीर्षितः वर्तते अतः तिङ् प्रत्ययेन ओदनरूपः कर्ता उक्तः अतः उक्ते कर्तरि प्रथमा भवति तेन ओदनः स्वयमेव पच्यते भावविहित इति नोच्यते तदा देवदत्तः कण्डूयते अत्रापि कण्ड्वादिभ्यः यक् इति सूत्रेण विहित यक् प्रत्ययः वर्तते अतः यक् प्रत्यय समभिव्याहृत तिङा फलाश्रयस्य बोधापत्ति स्यात् सामान्यतया चिण् प्रत्यय समभिव्याहृत तर्हि क्रमादमुं नारद इत्यबोधिसः इति मूलेव उक्तं खलु दीपजनबुध इति सूत्रेण अत्र चिण् प्रत्ययः वर्तते तर्हि सामान्यतया चिण् प्रत्यय समभिव्याहृत तिङा फलाश्रयस्य बोधः उच्येत तर्हि क्रमादमुं नारद इत्यबोधि इत्यादौ अपि फलाश्रयस्य बोधापत्ति स्यात् तथा सति क्रमादमुं नारद इत्यबोधि सः सः इत्यत्र प्रथमायाः अनापत्तिः अत एव भाव विहितत्वं चिणि यकि च विशेषणं दत्तं वर्तते तर्हि सकर्मक धातु समभिव्याहृतत्वमपि चिणि यकि विशेषणं भाव विधि विधेयत्वं भाव विधि विधेयत्वमपि चिणि यकि च विशेषणं दत्तं वर्तते तस्मात् अत्र फलाश्रय रूपः अर्थः केनचित् पदेन लभ्यः न वर्तते अतः अनन्यलभ्यो हि शब्दार्थः इति नियमेन द्वितीयायाः आश्रये शक्तिः एवं खलु अत्र भवतां पुनः प्रश्नः स्यात् आचार्याः कर्म इत्युक्ते क्रियाजन्यफलाश्रयः इति कुतः इदानीं कर्मसंज्ञाविधायकं सूत्रमस्ति कियान् कालः अस्ति कर्मसंज्ञाविधायकं सूत्रं कर्तुरीप्सिततमं कर्म इति वर्तते अपरञ्च सूत्रमस्ति तथा युक्तं चानिप्सितम् एवं खलु तर्हि कर्तुरीप्सिततमं कर्म इति सूत्रेण या कर्मसंज्ञा विधीयते
कर्म पदार्थे इच्छापि प्रविष्टा अस्ति कुतः इति चेत् इदं कर्मसंज्ञा विधायकं सूत्रं वर्तते कर्तुः ईप्सिततमं कर्म अत्र त्रीणि पदानि वर्तन्ते कर्तुः इति षष्ठ्यन्तं पदं ईप्सिततमं इति प्रथमान्तं पदं एवञ्च कर्म इति संज्ञाबोधकं प्रथमान्तं पदम् एवञ्च उद्देश्यकोटौ द्वे पदे स्तः विधेयकोटौ एकं पदम् अस्ति कर्तुः ईप्सिततमं कर्म भवति इत्युक्ते कर्तुः ईप्सिततमत्वम् उद्दिश्य अनेन सूत्रेण कर्मत्वं विधीयते एवं खलु अथवा कर्तुः ईप्सिततमं उद्दिश्य तादात्म्येन कर्म विधीयते अत्र कर्तुः इत्यस्य अर्थः भवन्तः जानन्ति अथवा मया अर्थः बोधनीयः इसका अर्थ जानते हैं आप लोग माने प्रायः लोग जानते हैं कि इसकी इसका प्रसंग इधर नहीं है यदि भवन्तः न जानन्ति चेत् अहं बोधयिष्यामि जानन्ति चेत् हाँ हाँ कर्तुः इत्यत्र कर्तृ इत्यस्मात् प्रातिपदिका षष्ठी विभक्ति ही हाँ नूनम सम्यक उक्तम अत्र एकम विशिष्टम मया बोधनीयम अस्ति एतत् सूत्रार्थ विषये तद् नूनम निवेदयिष्यामः अन्यथा बहुकाल पर्यन्तं ममापि बुद्धौ स विषयः न आरोहति स्म इदानीं यदा मणिद्राविड गुरुचरणानां पाठे अहम् उपविष्टवान् तदा ते वेदान्तम् अपाठयन् तदा मम बुद्धौ एषः विषयः आगतः अतः नूनं बोधयामि तर्हि कर्तृ शब्दात् षष्ठी विभक्तौ प्रातिपदिक कार्ये च कृते कर्तुः इति पदं निष्पन्नं भवति अत्र कर्तृपदार्थः स्वतंत्रपरः स्वतंत्र इत्युक्ते व्यापाराश्रय रूपः न तु कर्तृसंज्ञकपरः कथम इति चेत् अग्रे अहं वदामि एवञ्च अत्र या षष्ठी वर्तते सा अक्तस्य च वर्तमाने इति सूत्रेण कर्तरी अर्थे विहिता षष्ठी वर्तते एवञ्च इदानीं प्रत्ययार्थः अपि कर्ता एवञ्च प्रकृत्यर्थः अपि कर्ता तर्हि घटो घटः इतिवत् अत्र शाब्दबोधः न स्यात् तस्मात् अक्तस्य च वर्तमाने इति सूत्रेण विहितायाः षष्ठ्याः आश्रयमात्रम् अर्थः स्वीक्रियते न तु व्यापाराश्रयः अनन्यलभ्यो हि शब्दार्थः इति नियमेन तस्मात् ङस् प्रत्ययस्य अर्थः आश्रयः कर्तृ इत्यस्य अर्थः व्यापाराश्रयः प्रकृत्यर्थस्य प्रत्ययार्थे अभेदसम्बन्धेन अन्वयः एवञ्च कर्तुः इत्यस्य कः अर्थः जातः व्यापाराश्रयाभिन्न आश्रयः एवं खलु इदानीम् अत्र अक्तस्य च वर्तमाने इति सूत्रेण षष्ठी विहिता वर्तते खलु अत्र अक्तस्य च वर्तमाने इति सूत्रेण यदा षष्ठी स्वीक्रियते तदा लघुशब्देन्दुशेखरे घटं कृतवान् घटं करिष्यति इत्यादौ द्वितीया न स्यात् कर्मसंज्ञायाः अभावात् तस्मात् वर्तमानत्वम् अत्र अविवक्षितम् इति उक्तम्
शेखर व्याख्यान काले तस्य अर्थः भवद्भिः ज्ञातः स्यात्। तदुपरि प्रौढ मनोरमायाः व्याख्यानावसरे वैद्यनाथ पायगुंडे महाभागेन शेषे षष्ठी भवतु इति आपादनं कृतम्। अत्र अक्तस्य च वर्त यदि वर्तमानत्वस्य विवक्षा भवति तदा कटं करोति कटं करिष्यति इत्यादौ कर्मसंज्ञान स्यात्। यतो हि वर्तमान काली की इच्छा न वर्तते, भूतकाली की भविष्य काली की वा इच्छा वर्तते। तर्हि अत्र अक्तस्य च वर्तमाने इति सूत्रेण षष्ठी न करणीया, अपितु शेषे षष्ठी भवतु। एवञ्च यः अर्थः अक्तस्य च वर्तमाने इति सूत्रेण विहितायां षष्ठ्यां भवति सः अर्थः शेषे षष्ठी इति सूत्रेण स्यादेव। इदानीम् अक्तस्य च वर्तमाने इति सूत्रेण विहितायां षष्ठ्यां सत्यां कः अर्थः? व्यापाराश्रया भिन्न आश्रयवृत्ति व्यापार विशिष्ट फलाश्रयत्व प्रकारिका इच्छा निरूपित विषयताश्रयत्वं कर्मत्वं इति भवति। इदानीं शेषे षष्ठी इति सूत्रेण षष्ठी भवतु, तस्याः षष्ठ्याः अपि संबंध अर्थः। यदि इच्छायां संबंधः चिकीर्षितः तदा समवाय संबंधः, व्यापारे यदि कर्तुः अन्वयः इष्टश्चेत् तदापि समवाय संबंधः, सः संबंध एव षष्ठ्यर्थः भवतु। तदा तैः घटे नैल्यं करोति इत्यत्र घटस्यापि कर्मत्वापत्तिः आपादिता। कदा? सिद्धान्ते कर्तुः इत्यत्र केन सूत्रेण षष्ठी भवति? अक्तस्य च वर्तमाने। यदि शेषे षष्ठी स्यात् तदा कः दोषः आपादितः? घटे नैल्यं करोति इत्यत्र यथा नैल्य इत्यस्य कर्मसंज्ञा भवति तद घटस्यापि कर्मसंज्ञा स्या इति भावप्रकाश टीकायां आपादनं कृतं वर्तते। इदानीं जिज्ञासा स्यात् यत् शेष षष्ठी स्वीक्रियते तदा घटे नैल्यं करोति इत्यत्र घटस्य कर्मत्वापत्तिः भवति। यदा अक्तस्य च वर्तमाने इति सूत्रेण षष्ठी स्वीक्रियते तदा तु घटे नैल्यं करोति इत्यत्र घटस्य कर्मसंज्ञायाः आपत्तिः न भवति। कुतः? विषयः अवगतः? पक्षद्वयम् इत्युक्ते न स्यात्। इदानीं यदा अक्तस्य च वर्तमाने इति सूत्रेण षष्ठी विधातव्या चेत् ईप्सित शब्दः यौगिकः ग्राह्यः। ईप्सित शब्दः यौगिकः ग्राह्यः। कथम्? अक्तस्य च वर्तमाने अक्त प्रत्ययस्य या प्रकृतिः तदुपस्थाप्यः यः अर्थः तन्निरूपितं यत् कर्तृत्वं तद्वाचकात् प्रातिपदिकात् षष्ठी भवति इति सूत्रस्य अर्थः। तर्हि अक्तस्य च वर्तमाने इति सूत्रेण यदा अत्र षष्ठी विधातव्या तदा ईप्सित शब्दः यौगिकः स्वीकार्यः। यौगिकः इत्युक्ते ईप्सित इत्यत्र आप धातुः वर्तते, सन् प्रत्ययः अस्ति, अक्त प्रत्ययश्च वर्तते, अत्र तम प्रत्ययः अस्ति इति सर्वं योजयित्वा सर्वं प्रत्ययं योजयित्वा ईप्सित शब्दं निर्माय तदनन्तरं अक्तस्य च वर्तमाने इति सूत्रेण
षष्ठी विधातव्या। यदा शेष षष्ठी भवति तदा तु ईप्सित शब्दे यौगिकत्वं न अपेक्षते। तदा ईप्सित शब्दः इष्ट परः भवति। एवं खलु शेष षष्ठी पक्षे ईप्सित शब्दः इष्ट परः। अक्तस्य च वर्तमाने इति सूत्रेण यदा षष्ठी तदा ईप्सित शब्दः न इष्ट परः अपितु व्यापार विशिष्ट फलाश्रयत्व प्रकारिका इच्छा निरूपित विषयताश्रयत्व परः। इदानीं यदि ईप्सित शब्दः रूढः स्यात् तदा षष्ठ्याः आपत्तिः वर्तते। कथं कथं इत्युक्ते ईप्सित इत्युक्ते इष्टम्। ईप्सित इत्युक्ते इष्टम्। इष्टम् चतुर्विधं भवति। सुखम्, सुखसाधनम्, दुःखाभावः, दुःखाभावसाधनञ्च। सिद्धान्तलेशसङ्ग्रहे अयं विषयः भवद्भिः द्रष्टुं शक्यते। इष्टं चतुर्विधं, सुखं कस्यचित् सुखम् इष्टं वर्तते, एवं खलु। कस्यचित् सुखसाधनं यथा स्वापः, स्वापः भवताम् इष्टः अस्ति न वा? स्वापः सुखं न वर्तते, सुखसाधनम् अस्ति। स्वापः यदि क्रियते चेत् सुखं जायते, अतः सुखम् इष्टं। सुखसाधनम् इदानीं बैक् अपेक्षते खलु, बैक् सुखं नास्ति किन्तु सुखसाधनम् अस्ति, तर्हि सुखसाधनं भवताम् अपेक्षते न वा? अपेक्षते। एवञ्च दुःखाभावः इष्टं भवति, दुःखाभावसाधनञ्च। दुःखाभावस्य सम्पादकं यत् साधनम् अस्ति तत् साधनमपि अपेक्षते, एवं खलु। इदानीं हेल्मेट्, गन्त्रिचालने हेल्मेट् अपेक्षते न वा? हेल्मेट् दुःखाभावः नास्ति किन्तु दुःखाभावसाधनं वर्तते, तद् अपेक्षते न वा? अपेक्षते खलु। इदानीम् इष्टं चतुर्विधम् आगतम्। यदा शेषष्ठी स्वीक्रियते तदा कर्तुः इष्टं कर्मसंज्ञकं स्यात् इति सूत्रार्थः स्यात्। इष्टं चतुर्विधम् अस्ति, सुखं, साधनम्। तर्हि यथा नैल्यं सुखं सुखसाधनं वा वर्तते तद्वत् घटः अपि सुखसाधनम् अस्ति। तर्हि शेषष्ठीपक्षे सुखस्य सुखसाधनस्य दुःखाभावस्य दुःखाभावसाधनस्य च बोधकं यत् प्रातिपदिकं तस्य कर्मसंज्ञा अनेन सूत्रेण विहिता स्यात्। तथा सति घटे नैल्यं करोति इत्यत्र यथा नैल्यं सुखसाधनं वर्तते तद्वत् घटः अपि सुखसाधनम् अस्ति। तर्हि कर्तुः यत् सुखसाधनं यथा कुम्भकारः वर्तते स घटे नैल्यं करोति, यदि घटे नैल्यं जायते चेत् तस्य सुखं भवति। नैल्यं सुखं न वर्तते, सुखसाधनम् अस्ति, एवं खलु। तर्हि देवदत्तः घटे नैल्यं करोति इति वाक्यं वर्तते, अत्र कर्ता अस्ति देवदत्तः, तस्य सुखसाधनं किं वर्तते? नैल्यं। तस्य यथा कर्मसंज्ञा भवति तद्वत् घटस्यापि कर्मसंज्ञा स्यात्। अतः शेषष्ठी पक्षे घटे नैल्यं करोति इत्यत्र घटस्यापि कर्मत्वापत्तिः।
यदा अक्तस्य च वर्तमाने इति सूत्रेण षष्ठी स्वीक्रियते तदा तु इप्सित शब्दः रूढ़ी न वर्तते अपितु यौगिकः तदानीं कः अर्थः स्यात् कर्तृवृत्ति व्यापार विशिष्ट फलाश्रयत्व प्रकारिका या इच्छा तादृश इच्छा निरूपित विषयताश्रयत्वं कर्मत्वं कर्ता वर्तते देवदत्तः कुंभकारः कर्तृवृत्ति इच्छा वर्तते करोति इत्यत्र क्री धातुः उत्पत्ति अनुकूल व्यापारार्थकः तर्हि कर्तृवृत्ति व्यापार विशिष्ट फलाश्रयत्व प्रकारिका इच्छा उत्पत्त्याश्रयः नैल्यं भवतु इयमेव इच्छा वर्तते इयम् इच्छा विषयता सम्बन्धेन नैल्ये एव अस्ति घटे न वर्तते इति कृत्वा घटस्य अस्मिन् पक्षे कर्मसंज्ञा न भवति यदि घटेपि तादृशी इच्छा स्यात् उत्पत्त्याश्रयः घटः भवतु तर्हि नीलं घटं करोति इति वाक्यप्रयोगस्तु भवत्येव किन्तु इच्छा विरहदशायां घटस्य कर्मसंज्ञा न भवति इच्छा विरह दशायां तु घटे नैल्यं करोति अयमेव प्रयोगः इष्यते किन्तु स्यात् घटं नैल्यं करोति तस्मात् शेष षष्ठी स्वीकर्तुं न शक्यते इदानीं विषयः स्पष्टः अतः अत्र शेष षष्ठी न स्वीकरणीया अपितु अक्तस्य च वर्तमाने इति सूत्रेणैव षष्ठी स्वीकरणीया तर्हि कर्तुः इत्यस्य अर्थः व्यापाराश्रयाभिन्न आश्रयः इदानीम् आचार्यैः तथा किमर्थम् उक्तं यतो हि बहुवारं काश्यां घटे नैल्यं करोति इत्यत्र कर्मत्वापत्ति स्यात् किन्तु विषयः न स्पष्टः आसीत् एवं खलु अतएव तैः आशंकितं यत् विषयस्तु स्पष्टः किन्तु कर्मत्वापत्तिः कथं भवति पुनश्च अक्तस्य च वर्तमाने इति सूत्रेण षष्ठी स्वीक्रियते चेत् आपत्तिः कथं बारिता भवति इति तु न स्पष्टं यतो हि बहुत्र सभायां शेष षष्ठी स्वीकारे घटे कर्मत्वापत्तिः घटस्य कर्मत्वापत्तिः इति यथा लिखितं तथा शब्दतः अनुवादः कृतः बहुभिः किन्तु वस्तुतः आपत्ति अतएव आदौ एव अहम् उक्तवान् ममापि बुद्धौ आरम्भे नागच्छति स्म यत् शेष षष्ठी पक्षे कथं घटे नैल्यं करोति इत्यत्र घटस्य कर्मत्वापत्तिः अस्ति अक्तस्य च वर्तमाने इति सूत्रेण यदा षष्ठी स्वीक्रियते तदा कथं न भवति यदा सिद्धान्तलेशसङ्ग्रहस्य अध्ययनं कृतं तदा ईप्सितं चतुर्विधम् ईप्सितम् इत्युक्ते इष्टं चतुर्विधं सुखं सुखसाधनं दुःखाभावः दुःखाभावसाधनं च तदा अत्रत्यः ग्रन्थः बुद्धौ आगतः ओहोहो भावप्रकाशकाराणाम् अयम् आशयः वर्तते बहुदिनानन्तरम् अत एव अयं विषयः मया भवतां पुरतः निवेदनीयः आसीत् यत् शेषष्ठीस्वीकारपक्षे कथम् आपत्तिः भवति यदा अक्तस्य च वर्तमाने इति सूत्रेण षष्ठी स्वीक्रियते तदा कथं वस्तुतः प्राप्तिरेव नास्ति आपत्तिरेव नास्ति तस्याः आपत्तेः वारणमपि न अपेक्षते तर्हि कर्तुः इत्यस्य अर्थः व्यापाराश्रयाभिन्न आश्रयः ईप्सित इत्यत्र आप् धातुः वर्तते सन् प्रत्ययः वर्तते आप् धातोः अर्थः सम्बन्धः स च सम्बन्धः प्रकृतस्थले अत्र आप्लरी व्याप्तौ धातुः वर्तते आप्लरी व्याप्तिः इत्युक्ते सम्बन्धः तर्कसङ्ग्रहे तर्कभाषायां व्याप्तिः इत्युक्ते अविनाभावसम्बन्धः इति व्याख्यातं वर्तते व्याप्तिः कश्चन सम्बन्धविशेषः अतः अत्र प्रकृतस्थले व्यापार विशिष्ट फलाश्रयत्व रूपः सम्बन्धः आप धातोः अर्थः तर्हि आप धात्वर्थः व्यापार विशिष्ट फलाश्रयत्व रूपः सम्बन्धः
सन प्रत्ययार्थः इच्छा धातोः कर्मणः समान कर्तृकात् इच्छायां वा इति सूत्रेण विहितस्य सनः इच्छार्थकत्वात् सन प्रत्ययस्य अर्थः इच्छा। तर्हि व्यापार विशिष्ट फलाश्रयत्व इत्यस्य इदानीं प्रत्ययार्थे सनर्थ इच्छायां अन्वयः कर्तव्यः। तर्हि प्रकृत्यर्थस्य प्रत्ययार्थे न निरूपितत्वेन प्रकारता सम्बन्धेन अन्वयः व्यापार विशिष्ट फलाश्रयत्व प्रकारिका या इच्छा ईप्से इत्यस्य अर्थः जातः। अक्त प्रत्ययः वर्तते, अक्त प्रत्ययस्य अर्थः विषयताश्रयः। यतो हि एकः यद्यपि अयम् अक्त प्रत्ययः कर्मणि अर्थे विहितः वर्तते, किन्तु एकः नियमः वर्तते सविषयक धातु समभिव्यहारे कर्म प्रत्ययार्थः विषयताश्रयः। सविषयकाः के धातवः? ज्ञानार्थकाः, इच्छार्थकाः, कृत्यर्थकाः धातवः सविषयक धातवः भवन्ति। तर्हि ईप्स इत्यस्य धातु संज्ञा सनाद्यन्ता धातवः इति सूत्रेण जाता वर्तते। तर्हि ईप्स धातुः सविषयक धातुः अस्ति न वा? कथम्? अयं धातुः इच्छार्थकः वर्तते। तर्हि सविषयक धातु समभिव्याहृत कर्मणि विहित प्रत्ययः अक्त प्रत्ययः वर्तते। अयम् अक्त प्रत्ययः, तस्य अक्त प्रत्ययस्य अर्थः विषयताश्रयः। सविषयक धातु समभिव्याहृत कर्म प्रत्ययार्थः विषयताश्रयः इति नियमः। तर्हि अक्त प्रत्ययस्य अर्थः विषयताश्रयः। इदानीं विषयताश्रय पदार्थैक देश विषयतायां इच्छायाः निरूपितत्व सम्बन्धेन अन्वयः। अक्त प्रत्ययार्थः विषयताश्रयः, तदैक देशः विषयता, तस्यां विषयतायां सनर्थ इच्छायाः निरूपितत्व सम्बन्धेन अन्वयः। तर्हि ईप्सित इत्यस्य कः अर्थः जातः? व्यापार विशिष्ट फलाश्रयत्व प्रकारक इच्छा निरूपित विषयताश्रयः कर्म। इदानीं तम प्रत्ययार्थः प्रकर्षः। तम प्रत्ययार्थः प्रकर्षः, इदानीं तम प्रत्ययस्य अर्थः प्रकर्षः वर्तते। अनेन तमपा किङ्गतातिशयितत्वं द्योत्यते। तर्हि तद्विषये नियमः अस्ति, तम प्रत्ययस्य या प्रकृतिः तत्र प्रकारीभूतः यः अर्थः तद्गतातिशयितत्वं तमपा द्योत्यते। तर्हि तम प्रत्ययस्य प्रकृतिः वर्तते इयम् ईप्सित, तस्य अर्थः व्यापार विशिष्ट फलाश्रयत्व प्रकारिका इच्छा निरूपित विषयताश्रयः। तत्र प्रकारीभूतः अर्थः इच्छापि अस्ति, सम्बन्धोऽपि वर्तते, एवं खलु? तम प्रत्ययस्य प्रकृतिः ईप्सित इति, तस्य अर्थं पश्यन्तु, व्यापार विशिष्ट फलाश्रयत्व प्रकारिका इच्छा निरूपित विषयताश्रयः अर्थः। काठिन्यम् अनुभूयते किम्? तर्हि अत्र तम प्रत्ययस्य प्रकृतिः वर्तते ईप्सित इति, तस्य अर्थः व्यापार विशिष्ट फलाश्रयत्व प्रकारक इच्छा निरूपित विषयताश्रयः। तत्र विषयताश्रये इच्छापि विशेषप्रकार इत्युक्ते विशेषण, इच्छा विषयताश्रये विशेषणमस्ति, इच्छायाञ्च विशेषणं वर्तते आपधात्वर्थ व्यापार विशिष्ट फलाश्रयत्व। तर्हि तम प्रत्ययस्य प्रकृतिः ईप्सित इति, तदर्थे प्रकारीभूतः अर्थः सम्बन्धः इच्छा च। यदि अत्र तर्हि किं गतातिशयितत्वं तमपाद्योत्यते? तर्हि इदानीं तम प्रत्ययस्य
अत्यंतम सन्निकृष्ट पदार्थ कः अस्ति सनर्थ इच्छा तथि तर्हि सन्निकृष्टत्वात् इच्छा गतातिशयितत्वं तमपा द्योत्येत एवं खलु किंतु इच्छा गतातिशयितत्वं यदि तमपा द्योत्यते तथा सति टीका ग्रंथेषु कारागारं गच्छति इति प्रयोगः न स्यात् इति उक्तं वर्तते यतो हि कारागार गमनस्य कस्यचित् उत्कट इच्छा भवति मैं जेल जाऊं ये किसी की किंतु इदानीं कालः परिवर्तितः ये महान यही ही महान अपराधः क्रियते ते कारागारे एव आत्मानं सुरक्षितं मन्यन्ते तस्मात् कारागार गमनस्यापि इच्छा भवति किंतु इदानीं धार्मिकः नरकं गच्छति इति प्रयोगः न स्यात् कस्यचित् अपि धार्मिकस्य मृत्युकाले मृत्युकालानन्तरं नरकगमनेच्छा भवति न भवति अतः धार्मिकः नरकं गच्छति इति प्रयोगः न स्यात् इच्छागतातिशयितत्वं यदि तमपाद्योत्येत कस्यचित् भवति कोऽपि धार्मिकः मरणासन्नः वर्तते तम् उद्दिश्य यदि भवन्तः पृच्छन्ति कुत्र स्वर्गं नरकं वा स नरकं गन्तुम् इच्छति तर्हि यदि इच्छागतातिशयितत्वं तमपाद्योत्येत तथा सति धार्मिकः नरकं गच्छति इति प्रयोगे नरकस्य कर्मसंज्ञा न स्यात् अतः तमप टीकाग्रन्थेषु तु कारागारं गच्छति इति प्रयोगः न स्यात् इति अस्ति किन्तु तस्य स्थाने मया कश्चन अन्यः प्रयोगः योजितः अतः अध्ययनकाले यदि नरकं गच्छति कारागारं गच्छति अयमपि प्रयोगः यदि भवन्तः इममपि प्रयोगं प्राप्नुवन्ति चेत् तस्य कालक्रमानुसारेण शोधनं भवद्भिः करणीयम् एवं खलु तर्हि शङ्खजी कहिये तद् अग्रे अहं वदामि तथा युक्तं चानिप्सितम् इत्यनेन कथं न भविष्यति इति अग्रे अनुपदम् एव तस्यापि व्याख्यानं वर्तते भूषणग्रन्थे तर्हि नरकं धार्मिकः नरकं गच्छति इति प्रयोगः न स्यात् एवं खलु तद् वारणाय इदानीं सम्बन्धगतातिशयितत्वमेव तमपा द्योत्यते तर्हि व्यापारविशिष्टफलाश्रयत्वं सम्बन्धः वर्तते खलु वैशिष्ट्यनियामकतया एकः सम्बन्धः तमग्रहणेन लभ्यते स्वप्रयोज्यत्वरूपः सम्बन्धः एवञ्च कर्तृग्रहणात् स्ववाचकधातुवाच्यत्वरूपः सम्बन्धः लभ्यते तथा च इदानीं कर्तृवृत्ति व्यापार विशिष्ट फलाश्रयत्व प्रकारिका इच्छा निरूपित विषयताश्रयत्वं कर्मत्वं वैशिष्ट्यञ्च स्ववाचक धातुवाच्यत्व स्वप्रयोज्यत्व इत्युभय सम्बन्धेन कर्म पदार्थः सूत्राक्षरैः एतादृशः लब्धः देवदत्तः ओदनं पचति इत्यत्र कर्ता देवदत्तः कर्तृवृत्ति व्यापार विशिष्ट फलाश्रयत्व प्रकारिका इच्छा वर्तते विक्लित्यनुकूल व्यापार जन्य विक्लित्याश्रयः तण्डुलः भवतु इति इच्छा तादृश इच्छा निरूपित विषयता तण्डुले वर्तते विषयताश्रयत्वं तण्डुले अस्ति अत्र व्यापार वैशिष्ट्यं फले स्ववाचक धातुवाच्यत्व स्वप्रयोज्यत्व इत्युभय सम्बन्धेन वर्तते स्वं पच धातु तद् स्वं इत्युक्ते व्यापारः स्ववाचक धातुः पच धातु तद्वाच्यत्वं विक्लितौ फले वर्तते अतः स्ववाचक धातु वाच्यत्व सम्बन्धेन व्यापार वैशिष्ट्यं विक्लितौ आगतं स्वप्रयोज्यत्वं प्रयोज्यत्वम् इत्यस्य अर्थः यः साक्षात् जन्यः भवति स एव प्रयोज्यः कथ्यते यः जन्यजन्यः भवति स एव सोऽपि प्रयोज्यः कथ्यते यथा ग्रैंड फादर तर्हि पौत्रः ग्रैंड फादर प्रयोज्यः अस्ति एवञ्च पितुः प्रयोज्यः अपि पुत्रः वर्तते तर्हि पित्रा साक्षात् जन्यः वर्तते पुत्रः पितामहेन तु जन्यजन्यः अस्ति अतः पुत्रस्य कृते
प्रयोज्यत्व व्यवहारः भवति यः साक्षात् जन्यः भवति सोपि प्रयोज्यः भवति यः परंपराया जन्यः भवति सोपि प्रयोज्यः भवति तर्हि अत्र विक्लिति व्यापार व्यापारेण साक्षात् जन्या विक्लितिः वर्तते अतः व्यापार प्रयोज्या विक्लितिः अस्ति तर्हि स्वप्रयोज्यत्व स्ववाचक धातु वाच्यत्व इत्युभय संबंधेन व्यापार विशिष्टं फलं विक्लितिः तादृश फलाश्रयत्व प्रकारिका इच्छा विक्लित्याश्रयः तण्डुलः भवतु इत्याकारिका इच्छा इच्छा निरूपित विषयताश्रयत्वं तण्डुले वर्तते अतः तण्डुलस्य कर्मसंज्ञा भवति अवगतम् तर्हि इदानीं कर्म पदार्थे इच्छापि प्रविष्टा अस्ति न वा अस्ति खलु तर्हि भवद्भिः तु कर्म इत्युक्ते व्यापारजन्य फलाश्रयः कर्म एतावत् पर्यन्तम् एव उक्तम् इदानीं कर्म पदार्थस्तु सूत्राक्षरैः कर्तृवृत्ति व्यापार विशिष्ट फलाश्रयत्व प्रकारिका इच्छा निरूपित विषयताश्रयः कर्म पदार्थः लभ्यते कर्म पदार्थे इच्छा अपि प्रविष्टा वर्तते एवमेव तथा युक्तं चानिप्सितम् इत्यस्य यदि अर्थः क्रियते तर्हि इप्सिततमवत् क्रियया युक्तम् अनिप्सितमपि कारकं कर्मसंज्ञं स्यात् तर्हि तत्र इच्छाभावः अपि प्रविष्टः वर्तते तर्हि कर्मपदार्थे इप्सितत्वम् अनिप्सितत्वञ्च प्रविष्टं वर्तते तर्हि यथा आश्रये द्वितीयायाः शक्तिः तद्वत् इप्सितत्वे अनिप्सितत्वे च द्वितीयायाः शक्तिः स्यात् इति प्रश्नः तदा अत्र भवतां ग्रन्थे कर्म क्रियाजन्य फलाश्रयः इति लिखितं तत्र पुस्तके पश्यन्तु किन्तु अत्र कर्मपदार्थः कः विषयताश्रयः कर्मपदार्थः अत्र इच्छा प्रविष्टा अस्ति न वा अस्ति तर्हि देवदत्ता ग्रामं गच्छति इत्यत्र इच्छारूपः अर्थः केनचित् पदेन लभ्यः अस्ति नास्ति तर्हि यथा आश्रयः केनचित् पदेन लभ्यः न वर्तते अतः द्वितीयायाः आश्रये अर्थे शक्तिः तद्वत् इच्छापि केनचित् पदेन लभ्या न वर्तते अतः इच्छायामपि शक्तिः भवतु अनन्यलभ्यो हि शब्दार्थः इति न्यायेन एवमेव कर्मसंज्ञाविधायकम् अपरं सूत्रमस्ति तथा युक्तं चानिप्सितम् अत्र अनिप्सितम् तस्य अर्थ तथा युक्तं चानिप्सितम् ईप्सिततमवत् क्रियया युक्तं अनिप्सितमपि कारकं कर्मसंज्ञं स्यात् ईप्सिततमवत् क्रियया युक्तं अनिप्सितमपि कारकं कर्मसंज्ञं स्यात् अनिप्सितम् इत्यस्य अर्थः तादृश इच्छाभावः तर्हि तथा युक्तं चानिप्सितम् इति सूत्रेण या कर्मसंज्ञा विधीयते तत्र अनिप्सितत्वं प्रविष्टमस्ति न वा तर्हि यथा आश्रयः अनन्यलभ्यः तद्वत् कर्मपदार्थघटकतया प्रविष्टा इच्छा इच्छा भावो वा अनन्यलभ्यः वर्तते अतः इच्छाभावे आश्रये इच्छायाम् आश्रये च द्वितीया विभक्तेः शक्तिः कुतः न स्वीक्रियते इति प्रश्नकर्तुः आशयः तस्य समाधानं वदति कौण्डभट्टः इप्सितानिप्सितयोः संज्ञायामेव उपयोगः न तु तस्य वाच्यकोटौ प्रवेशः तस्य कः अर्थः अत्र केवलम् इच्छायाः कर्तुरीप्सिततमं कर्म इति सूत्रेण या कर्मसंज्ञा विहिता तत्र कर्मपदार्थतया इच्छा प्रविष्टा वर्तते अतः अस्याः इच्छायाः कर्मसंज्ञा सम्पादने एव उपयोगः वर्तते इच्छा तथा युक्तं चानिप्सितम् इति सूत्रेण अनिप्सितस्य कर्मसंज्ञा विहिता तर्हि अनिप्सितस्य कर्मसंज्ञा सम्पादने एव उपयोगः तस्य शाब्दबोधे भानं न भवति यथा पश्यन्तु
देवदत्तः घटं करोति अत्र घटस्य केन सूत्रेण कर्मसंज्ञा भवति कर्तुरीप्सिततमं कर्म इति सूत्रेण देवदत्तः घटं करोति इत्यस्मात् वाक्यात् कीदृशः बोधः देवदत्त कर्तृक घटकर्मक उत्पत्ति अनुकूलः व्यापारः अयं बोधः भवति तृणं स्पृशति देवदत्तः ग्रामं गच्छन् तृणं स्पृशति अत्र ग्रामस्य कर्मसंज्ञा कर्तुरीप्सिततमं कर्म इति सूत्रेण तृणस्य कर्मसंज्ञा तथा युक्तं चानिप्सितम् इति सूत्रेण किन्तु बोधः कः भवति देवदत्त कर्तृक ग्रामकर्मक गमनानुकूल व्यापाराश्रय अभिन्न देवदत्त कर्तृक तृणकर्मक ग्रामकर्मक देवदत्ता ग्रामं गच्छन् तृणं स्पृशति खलु तरी गमनानुकूल व्यापाराश्रया भिन्न देवदत्त कर्तृक तृण ग्रामकर्मक तृणकर्मक ग्रामकर्मक स्पर्शानुकूलो व्यापारः अयमेव बोधः भवति खलु तरी तृणस्य तु तथा युक्तं चानिप्सितम् इति सूत्रेण कर्मसंज्ञा ग्रामस्य तु कर्तु किन्तु अस्मात् वाक्यात् जायमाने शाब्दबोधे इप्सितत्वं अनिप्सितत्वं वा न भासते यदि भासेत तथा सति किं स्यात् अनिप्सित तृण कर्मक इप्सित ग्रामकर्मक स्पर्शानुकूलो व्यापारः उत्तरदेश संयोगानुकूल व्यापाराश्रया भिन्न देवदत्त कर्तृक अनिप्सित तृणकर्मक ईप्सित ग्रामकर्मक उत्तरदेश संयोग स्पर्शानुकूलो व्यापारः एतादृशः बोधः स्यात् किन्तु एतादृशः बोधः कस्यचिदपि न भवति सामान्यतया तृणकर्मक ग्रामकर्मक बोध एव भवति सर्वेषाम् अतः इप्सितानिप्सितयोः संज्ञायाम् एव उपयोगः वर्तते शाब्दबोधे तस्य भानं न भवति इति कृत्वा ईप्सिते अनिप्सिते वा द्वितीयायाः शक्तिः न स्वीक्रियते अवगतम् इदानीं तथा युक्तं चानिप्सितम् इत्यनेन धार्मिकः नरकं गच्छति इत्यत्र कर्मसंज्ञा कथं न भवति इति तस्य सूत्रस्य यदा श्वः अर्थं विचारयिष्यामः तदा वक्ष्यामः एतावत्पर्यन्तम् उक्त्वा शान्तिमन्त्रेण अस्य पाठस्य समाप्तिं कुर्मः शान्तिः ॐ श्रीकृष्णार्पणमस्तु। ॐ यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हिया सर्वविद्या स्वरूपांतां शारदां प्रणमाम्यहम् शारदां प्रणमाम्यहम्।